नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा मेल्पत्तूर् नारायण भट्टवादेन विरचितात् श्रीमन्नारायणीयात् नरसिंहावतारमिति पञ्चविंशतितम दशकात् समुद्रतः प्रथमः श्लोकः अहमत्र पठामि। स्तम्भे घट्टयदो हिरण्यकशिपोः कर्णौ समाजूर्णयन् आघूर्णज्जगदण्डदण्डकुहरो घोरस्थवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्बः कश्चन सम्पपादः चलितोऽप्यम्भोजभूर्विष्ठरात्। अथ श्लोकस्य पदच्छेदः। स्तम्भे घट्टयदः हिरण्यकशिपोः कर्णौ समाजूर्णयन् आघूर्णजगदण्डदण्डकुहरः घोरः तव अभूद् रवः श्रुत्वा यं किल दैत्यराजहृदये पूर्वं कदा अपि अश्रुतं कम्बः कश्चन सम्पपात चलितः अपि अम्भोजभूः विष्ठरात्। अनन्तरम् अन्वयः। स्तम्भे घट्टयदः हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णजगदण्डदण्डकुहरः तव घोरः रवः अभूत् यं श्रुत्वा दैत्यराजहृदये कदा अपि पूर्वम् अश्रुतं कश्चन कम्बः कश्चन सम्पपाद अम्भोजभूः अपि विष्ठरात् चलितः किल। अन्ते सारांशश्च। स्तम्भे प्रबिन्दन्तः हिरण्यकशिपोः कर्णपुटौ भिन्द्यन् प्रपञ्चमण्डलस्य अन्तः सर्वम् आघूर्णयन् भवतः घोरः भयानकश्च रवः तत्र आविर्बभूव। अभूतपूर्वम् अट्टहासं निशम्य असुरराजस्य हृदये प्रकम्पनम् अजायत। ब्रह्मापि स्वस्य आसनात् चलितवान् किल। एषः एव श्लोकस्य आशयः। धन्यवादः।